अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। इदानीं तत्र अस्माकं विषयः चलति आगमस्य प्रामाणिकता विषये चर्चा चलति। तत्र आगमस्य प्रामाणिकताम् आधारीकृत्य तत्र कारिका पञ्चकारिकाः न 30 आरभ्य 34 पर्यन्तम् अनुमानापेक्षया आगमस्य प्रामाणिकता इति विषये अस्माकं चर्चा चलति। तर्हि तत्र प्रथमः श्लोकः आसीत् न चागमादृते धर्मः तर्केण व्यवतिष्ठते ऋषीणामपि यज्ञानं तदपि आगमपूर्वकम्। तदनन्तरं द्वितीयः श्लोकः आसीत् धर्मस्य च अव्यवच्छिन्नाः पन्थानो ये व्यवस्थिताः न तान् लोकप्रसिद्धत्वात् कश्चित् तर्केण बाधते इति 31। तदनन्तरं पुनः अवस्थादेशकालानां भेदात् भिन्नासु शक्तिषु भावानाम् अनुमानेन प्रसिद्धिरतिदुर्लभा इति अग्रिमा कारिका। तर्हि एवं तिस्रः कारिकाः अथवा त्रयः श्लोकाः तत्र इदानीम् अभवत्। इदानीं पुनः श्लोकद्वयमपि अस्मिन् विषये अस्माभिः अग्रे द्रष्टव्यम् अस्ति। तत्र तत्र 33तमः श्लोकः अस्ति। तत्र वयं श्लोकमेकवारं पठामः, तदनन्तरम् अग्रे गच्छामः। अवस्थादेशकालभेदानां तु पूर्णम् अभवत् इति अहं चिन्तयामि। तत्र शक्तिप्रतिबन्धेन व्यभिचारात् च अनुमानस्य न सामर्थ्यम् इत्याह इति तत्र अग्रिमविषयः। एकनिमेषः। मम स्वास्थ्यं किञ्चित् सम्यक् इतः करणीयम्। अस्तु, अग्रे गच्छामः। तत्र श्लोकम् अहं वदामि, भवन्तः अपि वदन्तु, तथा वयम् अग्रे गच्छामः। निर्ज्ञातशक्तेर्द्रव्यस्य तां तामर्थक्रियां प्रति विशिष्टद्रव्यसम्बन्धे सा शक्ति प्रतिबध्यते। पुनरेकवारं। निर्ज्ञातशक्तेर्द्रव्यस्य
निर्ज्ञातशक्तेर्द्रव्यस्य तां तामर्थक्रियां प्रति तां ताम् अर्थक्रियां प्रति विशिष्टद्रव्यसम्बन्धे विशिष्टद्रव्यसम्बन्धे सा शक्ति प्रतिपद्यते। सा शक्तिः प्रतिबध्यते। एवं तर्हि अन्वयं पश्यामः, तस्य पदच्छेदं पश्यामः। निर्ज्ञातशक्तेः द्रव्यस्य तां ताम् अर्थक्रियां प्रति विशिष्ट द्रव्यसम्बन्धे सा शक्तिः प्रतिबध्यते इति अस्ति। अर्थात् पुनरेकवारं तत्र पश्यामः किं किमस्ति। निर्ज्ञातशक्तेः द्रव्यस्य तां ताम् अर्थक्रियां प्रति विशिष्ट द्रव्यसम्बन्धे सा शक्तिः प्रतिबध्यते इति पदच्छेदः। तत्र इदानीम् अन्वयं पश्यामः। तां ताम् इति, तां ताम् इत्युक्ते अनुरूपां, तां ताम् इत्युक्ते तत्तत् पदार्थानां योग्यतानुसारम् इति। तत्तत् पदार्थानां तां ताम् इति, तां ताम् इत्युक्ते तां ताम् अर्थक्रियां प्रति, तां ताम् अर्थक्रियां प्रति इत्युक्ते अर्थक्रिया नाम अर्थस्य वह्नेः, यदा उदाहरणं यदा यदा अर्थक्रिया एकैकस्य अर्थस्यापि काचित् क्रिया भवति, सा अर्थक्रिया इति भवति। यदा यदा उदाहरणं वह्नि, वह्नि इति अर्थः, पदार्थः, अर्थः इत्युक्ते पदार्थः, तस्य क्रिया अस्ति दाहादिः। वह्नि वह्नि इति तस्य अर्थक्रिया, अर्थस्य क्रिया अर्थक्रिया, अर्थो नाम पदार्थः, पदार्थस्य या निश्चिता क्रिया भवति सा क्रिया अर्थक्रिया इति उच्यते। अर्थक्रियाकारित्वम् इति अर्थक्रिया विषयः। तर्हि तां ताम् अर्थक्रियां प्रति, अर्थात् येषां येषां पदार्थानाम् अनुरूपाम् अर्थक्रियां प्रति, येषां येषां पदार्थानाम् अनुरूपां क्रियां प्रति, अर्थक्रियां प्रति इत्यस्य अर्थः। यदा उदाहरणाय एकः पदार्थः अस्ति वह्निः, तस्य क्रिया अस्ति दाहादिः, दाहकत्वं, दाहः तस्य क्रिया भवति। तर्हि एकैकस्यापि पदार्थस्य काचित् क्रिया निश्चिता भवति। सत्यमस्ति, सर्वे वयं जानीमः। जलमस्ति चेत् तस्य क्रिया अस्ति तत्र आर्द्रीकरणम् इति जलस्य क्रिया भवति, शैत्यं भवति। एकैकस्य पदार्थस्य, एकैकस्यापि पदार्थस्य काचित् अर्थक्रिया तु भवति, क्रिया भवत्येव, निश्चिता भवति। तर्हि तद् यदा उदाहरणार्थं वह्नेः इति वयम् उदाहरणं स्वीकृतवन्तः। तर्हि अर्थक्रिया नाम अर्थस्य क्रिया, अर्थस्य क्रिया नाम इतोपि विवरणं कुर्मः चेत् पदार्थस्य निश्चिता या क्रिया, योग्यता, अनुरूपा क्रिया, तद् अर्थक्रिया इति उच्यते। तर्हि तां ताम् अर्थक्रियां प्रति, अर्थात् अर्थस्य वह्नेः क्रिया दाहादिः, ताम् अर्थक्रियां प्रति तत्र किं भवति, तेषां विषये, अर्थक्रियायाः विषये, अर्थक्रियां प्रति निर्ज्ञातशक्तेः इति अपरः शब्दः। निर्ज्ञातशक्तेः, निर्ज्ञातशक्तेः इत्युक्ते निश्चितशक्तेः अपि, निश्चितशक्तेः इत्यर्थः। निश्चिता शक्तिः भवति, अर्थात् एका निश्चिता शक्तिः तत्र पूर्वमेव अर्थात् निश्चिता शक्तिः तत्र भवति। निश्चिता शक्ति इति निर्ज्ञातः, निर्ज्ञातः इत्युक्ते यदा तस्य किं भवति, तत्र
एक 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 शक्ति पूर्वमेव निश्चितमस्ति, तदेव निर्ज्ञातं नाम निश्चितम् इत्यर्थः। निश्चितशक्तिः अस्ति चेदपि तस्यापि किं भवति, तत्र तत्र वा तत्र पुनः यदा पश्यामः तां ताम् इत्यस्य वयम् अनुरूपाम् इति विवरणं कुर्मः। तां तां ब्राकेट् मध्ये अनुरूपाम्, अनन्तरम् अर्थक्रियां प्रति निर्ज्ञातशक्तेः, निर्ज्ञात अर्थात स्वरूप स्वभाव विषये निश्चिते स्वरूपं स्वरूपम् अनन्तरं तस्य स्वभावः च निश्चिते सति तादृशस्य द्रव्यस्य, तर्हि तादृशस्य निर्ज्ञातशक्तेः इति विशेषणमस्ति। कस्य विशेषणमस्ति? द्रव्यस्य, निर्ज्ञातशक्तेः द्रव्यस्य। अर्थात् तां ताम् अर्थक्रियां प्रति निर्ज्ञातशक्तेः द्रव्यस्य, अर्थात अर्थक्रियाया सह अर्थक्रियां प्रति निश्चित शक्ति अस्ति यस्य द्रव्यस्य, निश्चितशक्तेः द्रव्यस्य षष्टि, अर्थात एकस्य निश्चित शक्तेः द्रव्यस्य अर्थक्रियां प्रति किं भवति? सा शक्तिः किं एक शक्तिः निश्चिता अस्ति, निर्ज्ञातशक्तिः अस्ति। यदा यदा वह्नेः दाहकत्वं शक्तिः, वह्नेः दाहकत्वं शक्तिः, तर्हि तद् किं भवति इत्युक्ते तद् सर्वत्र भवति इति नास्ति, कुत्रचित् विशिष्टद्रव्यसम्बन्धे प्रतिबध्यते इति। अर्थात् कापि यदा निर्ज्ञाता शक्तिः अस्ति खलु द्रव्यस्य, सा शक्तिः किं भवति? विशिष्टद्रव्यसम्बन्धे, अर्थात अन्य पदार्थस्य अन्यस्य कस्यापि पदार्थस्य संपर्के किं भवति? प्रतिबध्यते। प्रतिबध्यते इत्युक्ते सा शक्तिः बाधिता भवति इत्यर्थः। अर्थात तस्य यदा उदाहरणम् अग्नि, तस्य अर्थक्रिया अस्ति दाहकत्वम्, अर्थात अर्थस्य शक्तिः अस्ति दाहकत्वम्। यदा वन्यादेः किं भवति? तत्र सा शक्तिः दाहजननसामर्थ्यम् अन्यद्रव्यसम्बन्धे अथवा विशिष्टद्रव्यसम्बन्धे प्रतिबध्यते इति उच्यते। तर्हि सा शक्तिः कथं वयम् अनुमानेन कर्तुं शक्यते इति प्रश्नः। यदा तत्र वयं पश्यामः, यदा अग्निः अभ्रे अभ्रे भवतु, अभ्रपटले वा चन्द्रकान्तादिद्रव्यसम्बन्धे तस्य दाहकत्वं प्रतिबध्यते। अग्नेः दाहजनकत्वं न भवति। यदा अभ्र अभ्र इति किमपि एवम् अभ्रपटलः इति एक किञ्चित् द्रव्यविशेषः, अभ्रः इति द्रव्यविशेषः। यदा अभ्रे अभ्रे यदा वयम् अग्निं स्थापयामः तर्हि अग्निप्रतिबद्धः भवति। तद् अभ्रपटलं दाहयितुम् अग्निः न शक्नोति। अभ्रपटलं दाहयितुं न शक्नोति। चन्द्रकान्तमणिः अस्ति। चन्द्रकान्तमणिः यदा अग्नौ स्थापयति अथवा अग्नि तस्य उपरि स्थापयति चेदपि किं भवति? चन्द्रकान्तमणेः दहनम् अग्निना न शक्यते। तर्हि भवन्तः कथम् अग्नेः दाहकत्वम् अस्ति इति निश्चित्य अनुमानेन तर्केण वक्तुं शक्यते? कुत्रचित् अस्ति, कुत्रचित् नास्ति इति वक्तव्यं भवति। अग्नेः दाहकत्वम् इति सर्वत्र अस्ति इति कथं वक्तुं शक्नोति? अनुमानेन अग्नेः अर्थक्रिया अस्ति दाहकत्वम्, अस्तु मान्यते, दाहादि तस्य अर्थक्रिया अस्ति। यदि तद् निर्ज्ञातशक्तिः अस्ति, तस्य शक्तिविषये वयं जानीमः, तर्हि यदा तां ताम् अर्थक्रियां प्रति निर्ज्ञातशक्तेः द्रव्यस्य विशिष्टद्रव्यसम्बन्धे द्रव्यस्य सा शक्तिः, द्रव्यस्य सा शक्तिः कीदृशी शक्तिः? निर्ज्ञातशक्तिः अथवा निश्चिता शक्तिः। यदा अग्नेः दाहकत्वमिव निश्चिता या शक्तिः भवति, सा शक्तिः विशिष्टद्रव्यसम्बन्धे यत्र अन्येन विशिष्टेन पदार्थेन सह संयोगे किं भवति? प्रतिबध्यते। प्रतिबध्यते इति अर्थात् सा शक्तिः नष्टा भवति इत्यर्थः। तर्हि तदेव तत्र
पश्यतु अत्र अत्र अनुमानेन कथं शक्यते यदा वयं वदामः अयं दहति इति वदामः अयं दहति कथं किमर्थं दहति अयं दहति अग्नित्वात् इति अयं दहति अग्नित्वात् इति अयं दहति अग्नित्वात् इति उच्यते तर्हि इति अयं दहति अग्नित्वात् इति इत्यादिभिः अनुमानैः न शक्यते दाहजनकत्वम् अनुमातुम् अर्थात् अयं दहति इति अग्नित्वात् किं वदति भवन्तः प्रमाणं कथमस्ति अयं दहति किमर्थम् अग्नित्वात् एतद् अग्निः अस्ति इति कारणेन इत्यादिभिः अनुमानैः किं न शक्यते दाहजनकत्वम् अनुमातुं न शक्यते किमर्थं न शक्यते चन्द्रकान्तादि प्रतिबन्धक द्रव्य समवधाने अग्नित्वस्य दाहजनकत्वं व्यभिचारादिति अर्थात् चन्द्रकान्तादि वस्तुषु पदार्थेषु द्रव्य संयोगे द्रव्य समवधाने किं भवति अग्नित्वस्य दाहजनकत्वं व्यभिचारः भवति तत्र तत्र यत्र किं भवति अन्वयः यत्र यत्र वह्निः यत्र वह्नेः यत्र किमस्ति वह्नेः शक्तिः नाम अयं दहति अग्नित्वात् इति अस्ति तर्हि अयं दहति अग्नित्वात् तर्हि यत्र न दहति तर्हि किं भवति व्यभिचारः भवति अन्वयः किमस्ति अयं दहति अग्नित्वात् अयं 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 न दहति इति यदि अवस्था भवति चेत् किं भवति तस्य अन्वयस्य व्यभिचारः भवति तत्र यदा यदा कार्पासे वा अन्य वस्त्रे वा कुत्र वा भवतु अग्निः दहति ज्वालयति दाहयति अभ्रपटले न चन्द्रकान्तमणौ न तर्हि कथं वक्तुं शक्नुमः तस्य दाहजनकत्वम् अनुमाने तर्हि वस्तुस्वभावः आशयः नाम किमस्ति वस्तुस्वभावः न अनुमानेन अवगन्तुं शक्यः किं किं स्व आगमादिति किं तु आगमादेवेति भावः तदेव वदति वस्तुस्वभावः लौकिकम् उदाहरणं दर्शयति वस्तुस्वभावः किं न अनुमानेन अवगन्तुं शक्यः वस्तुस्वभावः अवगन्तुं न शक्यः अनुमानेन तदर्थं किं करणीयं किम् आवश्यकं किन्तु आगमादेव इति भावः तत्र आगमादेव भवति वस्तुस्वभावस्य अवगमनं न तु अनुमानेन तत्तु न भवति इत्यर्थः इति तस्य आशयः तत्र वयं पुनरपि एकवारं तत्र अन्वयं पश्यामः तां ताम् अनुरूपाम् अर्थक्रियां प्रति निर्ज्ञातशक्तेः यस्य कस्य वा द्रव्यस्य तदा भवन्तः कुर्वन्तु यस्य कस्य वा द्रव्यस्य इति अस्माभिः वयम् अन्वये तत्र योजयामः यदा निर्ज्ञातशक्तेः यस्य कस्य वा द्रव्यस्य शक्ति निश्चिता अस्ति द्रव्यस्य सा शक्तिः अर्थात् निर्ज्ञातशक्तिः अस्ति खलु सा शक्तिः सा निश्चिता शक्तिः किं भवति विशिष्टद्रव्यसम्बन्धे विशिष्टद्रव्येण सह सम्बन्धः यथा भवति तत्र किं भवति प्रतिबध्यते इति श्लोकस्य अन्वयः तां ताम् अनुरूपाम् अर्थक्रियां प्रति निर्ज्ञातशक्तेः यस्य कस्य वा द्रव्यस्य सा शक्तिः तां ताम् अर्थक्रियां प्रति निर्ज्ञातशक्तेः द्रव्यस्य विशिष्टद्रव्यसम्बन्धे सा शक्तिः प्रतिबध्यते इति उक्तम् अर्थात् पूर्वोक्त सा शक्तिः अस्ति खलु तस्य प्रतिबन्धः भवति इति पूर्वम् उक्तम् तर्हि तेन तद् उक्त्वा वयम् अग्रे गच्छामः तावदेव तत्र तद् अत्यन्त सरला कारिका तत्र अधिकगूढार्थादिकं नास्ति वयम् अग्रे गन्तुं शक्नुमः
अग्रे एतं श्लोकमेकवारं पठामः श्लोकमेकवारं पठित्वा अग्रे गच्छामः पठामः निर्ज्ञातशक्तिर्द्रव्यस्य तां तामर्थक्रियां प्रति विशिष्टद्रव्यसम्बन्धे सा शक्ति प्रतिपद्यते प्रतिपद्यते इति इदानीम् अनुमानापेक्षया आगमस्य प्रमाणम् अस्ति इति अधिकमस्ति इति विषये इतोपि एका कारिका अस्ति तामपि कारिकां वयं पठामः तत्र विषयः एवमस्ति कारिकां पठामः तदनन्तरं वयम् अग्रे अस्य विवरणं प्रति गच्छामः यत्नेनानुमितोऽप्यर्थः कुशलैरनुमातृभिः अभियुक्ततरैरन्यै अन्यथैवोपपाद्यते यत्नेनानुमितोऽप्यर्थः कुशलैरनुमातृभिः अभियुक्ततरैरन्यै अन्यथैवोपपाद्यते अस्तु तर्हि अत्र एवं पश्यामः एतस्य अवतारिकां पश्यामः अवतारिकां दृष्ट्वा वयम् अग्रे गच्छामः तत्र एवमस्ति यदा एकेन तर्कस्य एवं स्वभावः अस्ति एकः कश्चन महापुरुषः कोऽपि तर्कः कृतः तेन कश्चन नियमः व्यवस्थितः अपि भविष्यति केनचित् महापुरुषेण कृतः तर्कः व्यवस्थितः भविष्यति तथा च तेन तर्केण धर्माधर्म प्रमितिः भविष्यति इति चेत् महापुरुषाणामपि कपिलकणादादीनां मिथः विप्रतिपत्तिदर्शनेन तदीयतर्काणामपि अव्यवस्थितत्वम् इत्याह विषयः एवमस्ति अर्थात् यदा उदाहरणं कपिलो नाम दार्शनिकः अनुमानप्रवीणः अस्ति कपिलः सांख्ययोगस्य द्रष्टा आचार्य कपिलः सांख्यदर्शनस्य आचार्यः ऋषिः सः किं कृतवान् जगतः कारणं प्रधानम् इति तर्केण कश्चन नियमः व्यवस्थितः अर्थात् सः उक्तवान् जगतः कारणं प्रधानमस्ति इति प्रधानम् इति तत्र दत्तमस्ति तर्हि तर्कः तत्र अनुमानमस्ति हेतुवादः कपिलः तु महापुरुषः अस्ति तत्र संशयः एव नास्ति तर्हि अन्ये तदनन्तरम् आगतैः सर्वैः दार्शनिकैः कपिलेन कपिलेन कृतः तर्कः एव
परम प्रमाणम् इति व्यवस्थितम् इति न उक्तवन्तः, केनापि न उक्तम्। तदनन्तरम् आगतः कणादः। कणादः उक्तवान् न्यायशास्त्रे तत्र न्यायशास्त्रे सः उक्तवान् किं तत्र कणादस्य मतमस्ति परमाणु अस्ति जगतः कारणमिति। वैशेषिकः कणादः, वैशेषिकदर्शन। गौतमः भिन्नम् उक्तवान् न्यायशास्त्रे। तदनन्तरम् आगतः मीमांसकः जैमिनी, तस्य मतं भिन्नम्। एकैकस्यापि जगतः कारणविषये वेदान्ते तु जगतः कारणमिति भ्रमः इति मिथ्या इति विवर्तः इत्यादिकं तत्र। तर्हि एकस्यैव जगतः कारणम् इति विषये कालानुसारम् एकैकैः तार्किकैः अपि दार्शनिकैः अपि स्वतर्कानुसारम् अग्रे अग्रे भिन्नम् उक्तवन्तः। तर्हि वयं कुत्र वक्तुं शक्नुमः? अनुमानेन तर्केण किं भवति? व्यवस्थित कश्चन नियमः भवति इति। तदेव अत्र अवतारिकायाम् आचार्यः वदति, केनचित् महापुरुषेण कृतः तर्कः व्यवस्थितः भविष्यति। तथा च तेन तर्केण धर्माधर्म, अस्माकं विषयः किमस्ति? तर्केण धर्म अधर्म ज्ञानं भवति वा इति अस्ति अस्माकं विषयः। तर्हि तर्केण धर्माधर्म प्रमितिः भविष्यति इति अस्ति चेत् महापुरुषाणामपि कपिलकणादादीनां मितः विप्रतिपत्तिदर्शनेन कथं वक्तुं शक्यते? यदि वयं वदामः धर्माधर्म प्रमिति नाम ज्ञानं, धर्माधर्मज्ञानं तर्केण भवितुम् अर्हति चेत् एकैकः अपि कपिलकणादादीनां मिथः विप्रतिपत्ति कथं? कारण तर्केण तु यदि सत्यं ज्ञायते तर्हि यदा कपिलेन यदुक्तं तदेव कणादेनापि वक्तव्यं, तदेव मीमांसकेन जैमिनिनापि वक्तव्यं, तदेव बादरायणेन वेदान्तशास्त्रेषु वक्तव्यं। तथा न दृश्यते। तत्र एतेषां मध्ये किं दृश्यते? एतेषां मध्ये परस्परं विप्रतिपत्तिः दृश्यते। यदि परस्परं विप्रतिपत्तिः दृश्यते तर्हि वयं कथं वक्तुं शक्नुमः एवं प्रमितिः भवति इति? न शक्यते। तर्हि तेन तर्कः तु अनुमानं तर्कः अथवा हेतुवादः तु किमस्ति? आगमापेक्षया प्रबलं नास्ति इति, प्रामाणिकत्वं तस्य तावत् नास्ति इति आचार्यः पुनरपि एतेन श्लोकेन पुनरपि उच्यते, आचार्येण उच्यते। स एव विषयः इदानीम्। अर्थात् एकैकस्य महापुरुषस्यापि तर्केण यः धर्मः वा अधर्मनिर्णयः कृतः तत्र तथा न दृश्यते। एकनिमेषः। तर्हि महापुरुषाणामपि तर्केण धर्माधर्मविषये निर्णयः तु न भवति इति अस्मत् मतम्। अस्माकं मतं क्लियर् अस्ति, स्पष्टमस्ति। किं? धर्माधर्मनिर्णयः अनुमानेन वा हेतुवादेन वा तर्केण समानार्थकशब्दः असम्भवः इति अस्माकं मतम्। क्लियर् अस्ति, आचार्यः स्पष्टं दर्शयति। तस्य कृते एषा कारिका, तं विषयम् उपस्थापयितुम् एषा कारिका। यत्नेन अनुमितः अपि अर्थः कुशलैः अनुमातृभिः अभियुक्ततरैः अन्यैः अन्यथा एव उपपाद्यते इति कारिकायाः पदच्छेदः। यत्नेन
अनुमितः अपि अर्थः कुशलैः अनुमातृभिः अभियुक्ततरैः अन्यैः अन्यथा एव उपपाद्यते। तर्हि कुत्र प्रामाणिकता अस्ति इति प्रश्नः। यदा तत्र कथमस्ति कुशलैः अनुमातृभिः, कुशलैः अनुमातृभिः, अनुमाता अनुमाता नाम अनुमातृशब्दः, अनुमाता अनुमातारौ अनुमातारः, अर्थात अनुमाता नाम यः अनुमान विषये प्रवीणः कुशलः इत्यर्थः। अनुमाता अनुमानं यः आश्रयति सः अनुमाता, अनुमानेन सर्वं निश्चिनोति यः सः अनुमाता। अनुमाने चतुरः कुशलः, यतः कुशलैः अनुमातृभिः के अनुमातारः सन्ति कपिलादिभिः, कपिलः, पतञ्जलिः, कणादः, गौतमः, जैमिनिः, बादरायणः, एते सर्वे कुशलाः अनुमातारः। तैः अनुमातृभिः कपिलादिभिः यत्नेन, महता यत्नेन, एवं सरलतया नास्ति, प्रयत्नेन अनुमितः, कुशलैः अनुमातृभिः यत्नेन प्रयत्नेन अनुमितः अपि, अनुमतः अपि अर्थः। कीदृशः अर्थः? यदा उदाहरणं तत्र पूर्वम् उक्तवान्, जगतः कारणं प्रधानम् इत्येवं रूपः अर्थः। एषः अर्थः अनुमितः अर्थः। अनुमितः अर्थः, अर्थः इति अत्र तत्त्वम् इत्यर्थः। अर्थः इत्यस्य तत्त्वम् इत्यर्थः। अर्थात् कुशलैः अनुमातृभिः यत्नेन अनुमितं तत्त्वम् अपि। तत्त्वम् इति एतादृशं तत्त्वं किं? जगतः कारणं प्रधानम् इति तत्त्वं, जगतः परमाणुः, परमाणुः जगत्कारणम् इति तत्त्वम्। एते सर्वे तत्त्वानि, एतानि तत्त्वानि। तर्हि कपिलेन उक्तं जगतः कारणं प्रधानम् इति एवं रूपः अर्थः। अन्यैः अन्यैः अभियुक्ततरैः कणादादिभिः, अभियुक्ततरैः इत्युक्ते कः अर्थः? पूर्वतन दार्शनिकान् अपेक्षया किञ्चित् अधिकं ज्ञानं यस्य अस्ति सः अभियुक्ततरः। अभियुक्ततरः नाम कः अर्थः? पूर्वं यः कपिलः यद् दृष्टवान्, कपिलापेक्षया नवीनः, अथवा कपिलापेक्षया अनुमाने इतोपि समर्थः, चटुलः, कुशलः, सः अभियुक्ततरः। तादृशाः अन्येपि सन्ति अभियुक्ततराः। तर्हि तेषां तृतीया बहुवचने अभियुक्ततरैः, अभियुक्ततरैः कणादादिभिः। पूर्वं कपिलः आसीत्, कपिलादिभिः